ओम शं शनिश्चराय नमः। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। दशरथ उवाच कोणान्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुराः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपण्डगाश्च पीड्यन्ति सर्वे विषमास्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमास्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमास्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांसगुणान् दानैर्लोहान् नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनं ध्यानगतोऽपि सूक्ष्मास्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यन् पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभोर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधा दृग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्याष्टकं यः पठति प्रभाते नित्यं सुपुत्रे पशुबान्धवैः च लभेच्च सौख्यं भुवि भोगयुक्ता प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरी शनैश्चरो मन्दः पिप्लादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडां न कदाचित् संभविष्यति। ओम शं शनिश्चराय नमः।